तो आप सभी जानते हैं कि स्वभाव होता है किसी किसी का, पैदल चल रहा है, मार्ग में पैदल चल रहा है और पुस्तक पढ़ते जा रहा है। ट्रेन में लोग सीट में बैठ गए और पुस्तक पढ़ रहे हैं, ट्रेन चल रही है। तो जनानाम अयम स्वभावः, केचन जनानाम अयम स्वभावः भवति यद हस्ते पुस्तकमादाय क्रोश पर्यंतम नैरन्तर्येण अध्ययनं करोति पठति, मध्ये मध्ये विच्छेदः न भवति। एवं कृते उदाहरणं वर्तते क्रोशम अधीते। तो अत्रापि कर्तृवाचकं पदं नास्ति, कर्तृवाचकस्य पदस्य अभावात् तत्पदस्य योजनं क्रियते, आक्षेपः क्रियते वा। तो देवदत्तः क्रोशम अधीते। अध्ययन रूपा या क्रिया तस्याः क्रियायाः आश्रयः देवदत्तः। देवदत्त माध्यमेन तस्याः अध्ययन क्रियायाः निरंतर संयोगः वर्तते मार्गवाचकेन क्रोश शब्देन सह। अतः अत्रापि मार्गवाचकेन क्रोश शब्देन सह अध्ययन क्रियायाः निरंतर संयोग सत्वात् अत्रापि क्रोश शब्दात् द्वितीया विभक्ति जायते। एवमेव तृतीयम् उदाहरणम् अस्ति क्रोशम गिरिः। गिरिः नाम पर्वतः। इतना बड़ा पर्वत है कि 1 कोस तक, 3 मील तक, 1 कोस तक कहीं भी उसका विच्छेद नहीं है। अर्थात पर्वतस्य या सत्ता क्रोशं गिरिः अस्ति। तो पर्वतस्य या सत्ता तन्निष्ठायाः सत्तायाः क्रोशेन सह निरंतर संयोगः वर्तते, अर्थात मध्ये व्यवच्छेदः न वर्तते। जैसे आप देखते होंगे कि कोई पुल, कोई सेतु इतना लंबा है कि उसकी लंबाई 1 कोस की है, तो कभी भी उसका बीच में व्यवच्छेद नहीं होता है। एवमेव पर्वतः एवं भूतः वर्तते यस्य पर्वतस्य क्रोशेन सह संबंधः निरंतर संबंधः वर्तते। एवं अतः अत्यंत संयोग क्रोशेन सह मार्गवाचकेन सह पर्वतस्य निरंतर संयोग सत्वात् अत्रापि क्रोश शब्दात् द्वितीया विभक्ति भवति। अनन्तरं पृच्छ्यते अत्यंत संयोगे किं। भवन्तः स्वयमेव जानन्ति, सम्यक् अनुभवन्ति च यद् केषाञ्चित् छात्राणाम् अयं स्वभावः भवति। एकस्मिन् दिने कक्षायाम् आगत्य पठिष्यति, 28 दिने नागमिष्यति। 30 दिनात्मके मासे दिनद्वयम् आगच्छति, 28 दिनं यावत् नागच्छति। ये छात्र आप खूब जानते हैं, छात्रों को देखते हैं कि कई ऐसे अनेक छात्र होते हैं, एक दिन कक्षा में आएंगे और 29 दिन कक्षा में नहीं आएंगे। क्या कक्षायाः सह चंद्रकांत चौबे, आप अपनी माइक बंद करिए। तो कक्षायाः सह किं तस्य छात्रस्य निरंतर संयोगः वर्तते। कक्षायां यद् अध्ययनं भवति तेन अध्ययनेन सह किं तस्य छात्रस्य निरंतर संयोगः अत्यंत संयोगः वर्तते। यतोहि व्यवच्छेद रहितः यः संयोगः भवति तस्यैव संयोगस्य कृते अत्यंत संयोगः, तस्यैव संयोगस्य कृते अत्यंत संयोगः इति व्यवहारः जायते। यदि कश्चन जनः 30 दिनात्मके मासे दिनद्वयम् आगच्छति, 28 दिनं यावत् न आगच्छति, तदा तस्य कक्षया सह संबंधस्तु जातः, कक्षया सह संयोगस्तु जातः, किंतु तस्य निरंतर संयोगः न जातः, मध्ये व्यवच्छेदः जातः। यदि व्यवच्छेदः भवति चेत्
अत्यंत संयोगः न अत्यंत संयोगः इति न वक्तुं शक्यते। अत्यंत संयोगाभावे तत्र द्वितीया विभक्तेः विधानं नैव जायते। तदेव कथयति अत्यंत संयोगे किं मासस्य द्विराधीते। अर्थात महीने में 2 दिन पड़ता है। 63 दिनात्मकेषु कालेषु मध्ये दिनद्वयं पठति, 28 दिनं यावत् न पठति। तो पठन क्रिया सह संबंधस्तु जातः इति सत्यं, किंतु अत्यंत संयोगः न जातः, मध्ये महान् वैच्छेदः। अतः अत्यंत संयोगत्वाभावात् अत्र द्वितीया विभक्तिः न भवति। अतः षष्ठी विभक्तिः जाता मासस्य द्विः अधीते। एवमेव क्रोशस्य एक देशे पर्वतः यावत जितनी भी दूरी है उसमें जो या क्रोशात्मिका यह क्रोशात्मकः मार्गः वर्तते, जो क्रोशात्मक मार्ग है उस मार्ग में किसी एक देश में पर्वत है और 80% मार्ग पर्वत से रिक्त है। इस पर्वत का भी अत्यंत संयोग नहीं कह सकते हैं। क्रोशात्मके मार्गे यदि निखिलेपि मार्गे निखिलेपि क्रोशे पर्वतस्य संबंधः भवति चेत तदा तो अत्यंत संयोगः। यदि एकस्मिन् देशे एव संबंधः एकेन देशेन सह एव संबंधः वर्तते चेत निरंतर संयोगः नास्ति। निरंतर संयोगत्वाभावात् अत्रापि कर्म प्रवचनीय संज्ञा न भवति। असत्यं मया उक्तं कर्म प्रवचनीय संज्ञायाः प्रकरणमेव नास्ति। इदानीं द्वितीया विभक्तेः विधानम् अत्र न भवति। क्रोशेण सह निरंतर संयोगः पर्वतस्य न विद्यते इति ध्वनयितुम् एव तत्र एक शब्दस्य उपादानं कृतम्। एक देशस्य क्रोशस्य एक देशे, तो एक देशस्य एक देशस्य इति पदस्य उपादानस्य इदमेव तात्पर्यं यद् संपूर्णेन सह संपूर्ण देशेन सह निखिल देशेन सह पर्वतस्य संबंधः नास्ति। एवमेव द्विराधीते इत्यत्र द्विशब्दस्य एतदर्थमेव उपादानं कृतं यत् 30 दिनात्मकेन मासात्मक कालेन सह अध्ययन क्रियायाः निरंतर संबंधः न वर्तते। अतः तत्रापि द्वितीया न भवति इति द्वितीया प्रकरणम्। स्वौजसमौट् इत्यनेन सूत्रेण द्वितीया विभक्तेः विधानं कस्मिन् अर्थे भवति इति निर्णायकं द्वितीया विभक्ति विधान द्वितीया कारकम् इति प्रकरणम् इदानीं समाप्तम्। क्रमे विभक्तिक्रमे तृतीया विभक्तिक्रमे तृतीया विभक्तिः वर्तते, प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः। तो तृतीया विभक्तौ तृतीया विभक्ति कुक्षि प्रविष्टाः त्रयः प्रत्ययाः सन्ति। टा भ्यां भिस् इति। ध्यानेन शृण्वन्तु भवन्तः। तृतीया विभक्ति कुक्षि प्रविष्टाः त्रयः प्रत्ययाः सन्ति। तृतीया विभक्ति जिस समुदाय के लिए जिसके लिए तृतीया विभक्ति का व्यवहार करते हो उसमें से 3 प्रत्यय आते हैं। एक प्रत्यय है टा, दूसरा है भ्याम, तीसरा है भिस्। अतः तृतीया विभक्तौ त्रयः प्रत्ययाः तेषां प्रत्ययानाम् अर्थः कः भवति इति निर्धारयितुम् इदं यह कारक प्रकरण का तृतीया विभक्ति आरंभ करने जा रहे हैं।
जिसका प्रथम सूत्र है स्वतंत्र कर्ता। ये तृतीय कारक का प्रथम सूत्र है कौन? स्वतंत्र कर्ता। तत्र स्वतंत्र कर्ता, इस सूत्र का क्या अर्थ है? तो जो स्वतंत्र होता है उसकी कर्तृ संज्ञा होती है। इससे जो है किसी अर्थ की स्पष्टता नहीं हो रही। जो स्वतंत्र होता है उसकी कर्तृ संज्ञा होती है। तो स्वतंत्रेण किम विवक्षितम, किन नाम स्वातंत्र्यम, अतः स्वतंत्रस्य पूर्वं परिभाषा कर्तव्या। यदा स्वातंत्र्यस्य अर्थस्य ज्ञानं भविष्यति तदा स्वातंत्र्यम् उद्दिश्य कर्तुरपि विधीयमानं कर्तृज्ञानमपि भविष्यति। तो स्वतंत्र शब्दः, अत्र स्वतंत्र शब्दे कश्चन समासः वर्तते, स च समासः प्रदर्शनीयः अस्ति। स्वम् आत्मानं तंत्रं शासनम् अस्य इति स्वतंत्रः। स्वम् आत्मानं तंत्रम् अस्य इति स्वतंत्रः। तंत्र शब्दः विस्तारात् तनुविस्तारे इत्यस्मात् धातोः ष्टृनित्यादि प्रत्यय कृते सति तंत्र शब्दः निष्पद्यते। तंत्र शब्दस्य अनेके अर्थाः। एवमेव स्वशब्दस्यापि अनेके अर्थाः, किन्तु अत्र तंत्र शब्दः प्रधानपरः, स्वं शब्दः आत्मपरः। अतः स्वं आत्मानं तंत्रं प्रधानम् इति स्वतंत्रः। यथा एतेन तात्पर्यं किम आयाति, जैसे कि आत्मा के विषय में आप खूब गीता में पढ़े होंगे, नैनम छिन्दन्ति शास्त्राणि नैनम दहति पावकः इत्यादि। आत्मा नित्य है, विभु है, व्यापक है। आत्मा को कोई बांध नहीं सकता। बंधन और मोक्ष मन का ही होता है इत्यादि रीति से आत्मा के स्वातंत्र्य का विवेचन किया है। अर्थात आत्मा सर्वथा स्वतंत्र भवति। आत्मा सर्वथा आत्मनि सर्वथा प्राधान्यं वर्तते। तो यथा आत्मनि सर्वथा प्राधान्यं वर्तते तद्वत् ये यस्य मांसपिंडे आत्मावत् सर्वथा प्राधान्यं भवति तस्य कर्तृ संज्ञा भवति। अर्थात इतरानधीनत्वम्। एतेन तात्पर्यम् आयाति इतरानधीनत्वम्, जो दूसरे के अधीन ना हो। जैसे आत्मा किसी के अधीन नहीं है, उसी तरह जिसका जो व्यापार दूसरे व्यापार के अधीन न हो उसको कहते हैं स्वतंत्र। इतरानधीनत्वम् यह व्यापारः द्वितीय व्यापाराश्रितः न भवति, द्वितीय अन्य कारकाश्रितः न भवति। सः व्यापारः स्वतंत्र पदवाच्यः तद व्यापाराश्रयस्य कर्तृसंज्ञा भवति। यथा विचारयन्तु, देवदत्तः काष्ठेन स्थाल्याम् ओदनं पचति। देवदत्तः काष्ठैः स्थाल्याम् ओदनं पचति। अत्र पाकक्रिया वर्तते। पाकक्रियायाः सहायभूताः अन्ये व्यापाराः सन्ति। काष्ठवृत्तिरपि व्यापारः काष्ठवृत्तिरपि व्यापारः पाकक्रियायाः सहायकः। एवमेव स्थालीवृत्ति व्यापारः, एवमेव ओदनवृत्ति व्यापारः। देवदत्तः काष्ठैः स्थाल्याम् ओदनं पचति इत्यत्र काष्ठपि कारकं स्थाली अपि कारकं।
अथ च ओदनमपि कारकं देवदत्तः अपि कारकमेव विद्यते। सर्वेषु कारकेषु व्यापारः विद्यते। स्थाल्यां व्यापारः अस्ति, धारणरूपव्यापारः। काष्ठेषु व्यापारः वर्तते, ज्वलनरूपः व्यापारः। ओदनेषु व्यापारः वर्तते, द्विधा भवनरूपः व्यापारः। द्विधा भवन व्यापारेण ओदने विक्लितिः उत्पद्यते। किंतु जब तक लकड़ी नहीं जलाएंगे तब तक बटलोई का पानी गर्म नहीं होगा, और जब तक बटलोई का पानी गर्म नहीं होगा तब तक उसमें डाला हुआ जो चावल है वो चावल इधर उधर नहीं घूमेगा, और यदि उसमें द्विधा भवन नहीं होगा तो उसमें पाकक क्रिया निष्पन्न नहीं होगी। एवं रीत्या ओदन निष्ठा या विक्लिति तस्याह विक्लितेः उपपत्तये अनेक व्यापाराणां सहयोगः अपेक्षते। काष्ठवृत्तीयः व्यापारः ज्वलनरूपः तद्वृत्ति व्यापारः अपेक्षते। एवमेव स्थाल्यां यह व्यापारः वर्तते आधान रूपः, वो अपने ऊपर धारण करती है, ओदन को धारण करती है, तो आधान रूपः यह व्यापारः सः व्यापारः अपि अपेक्षते। ओदन निष्ठा यह व्यापारः सह व्यापारः अपि अपेक्षते, द्विधा भवन रूपः। किंतु क्या लकड़ी स्वयं जल सकती है? क्या पानी अपने से बटलोई में जा सकता है? क्या चावल अपने से द्विधा भवन हो सकता है? क्या भोजनालय में जो रखा हुआ पात्र है वो अपने से चल करके क्या गैस के ऊपर चढ़ जाएगा? न भवति, न दृश्यते। कश्चन चेतनः एव चेतन सहयोगेनैव अन्येषु कारकेषु अचेतनेषु व्यापारः भवति। स्थाली अचेतना, काष्ठम अचेतनम, अथ च ओदनमपि अचेतनम। अचेतनेषु यह व्यापारः भवति सह व्यापारः चेतन संयोगेन जायते। अतः देवदत्त वृत्ति यह व्यापारः तद व्यापाराधीनमेव अन्येषु कारकेषु यद व्यापारः यह व्यापारः सह व्यापारः वर्तते। देवदत्त वृत्ति यह व्यापारः तद व्यापाराधीनमेव व्यापारः भवति। अचेतन वृत्ति व्यापारः अचेतन कारक वृत्ति व्यापारः। अतः ओदन वृत्ति यह व्यापारः ओदन काष्ठ स्थाली वृत्ति यह व्यापारः सह व्यापारः देवदत्त वृत्ति व्यापाराधीनत्वम् अस्ति तेषु व्यापारेषु। अथ च देवदत्त वृत्ति यह व्यापारः तस्मिन् व्यापारे अन्य अनधीनत्वम् अस्ति, अर्थात वह दूसरे के अधीन नहीं है। अतः एवंच अन्यानधीनत्व रूपः यह व्यापारः देवदत्त वृत्ति तद व्यापाराश्रयस्य देवदत्तस्य कर्तृसंज्ञा भवति। अयमेव अर्थः स्वतंत्रः कर्ता इति सूत्रस्य। क्रियायां स्वातंत्रेण विवक्षितः अर्थः कर्ता भवति। यही सूत्र का अर्थ है कि क्रिया में जिसकी स्वातंत्रेण विवक्षा हो उसी स्वातंत्रेण विवक्षित कारक की कर्तृसंज्ञा होती है। यहाँ के अत्र स्वातंत्रेण विवक्षितस्य इत्यस्य इदमेव तात्पर्यम् यद्वृत्ति व्यापारे यस्मिन् व्यापारे अन्य अधीनत्वं नास्ति तद व्यापारः एव स्वातंत्रेण विवक्षितः भवति। अथ च स्वातंत्रेण विवक्षित व्यापाराश्रयस्य कर्तृसंज्ञा अतः स्वतंत्रः कर्ता इति। कर्तृशब्दे कर्ता शब्दः प्रथमायाः एकवचनस्य रूपं कर्ता शब्दः इति। क्री धातोः त्रिच प्रत्यये सति कृते सति
कर्तृ इति शब्दः निष्पद्यते। कर्तृशब्दात् प्रथमायाः एकवचने कर्ता इति भवति। तत्र कर्ता क्री धातुः यत्नार्थकः, तृच प्रत्ययः व्यापारार्थकः। यतः यत्नरूपः व्यापारः प्रकृत्यर्थेनैव लभ्यते, अतः आश्रयमात्रं त्रिच प्रत्ययस्य अर्थः भवति। अतः कर्तृ इत्यस्य अर्थः यतनाश्रयः, यतनोनां व्यापारः, व्यापाराश्रयः। तो यह व्यापाराश्रयः भवति सः एव कर्ता इति। कर्तृपदजन्यः यः अर्थः तेन अर्थेनैव इदं लभ्यते। यद् यः व्यापाराश्रयः भवति सः कर्ता, किन्तु सच व्यापारः स्वातन्त्र्येण विवक्षितः स्यात्। अतः स्वातन्त्र्येण विवक्षित व्यापाराश्रयस्य कर्तृसंज्ञा अयमेव अर्थः स्वतन्त्रः कर्ता इति सूत्रस्य। अग्रिमं सूत्रं वर्तते साधकतमं करणम्। साधकतमं करणम् इति सूत्रम्। यतोहि तत्र कारणं किमस्ति, यदि अग्रे सूत्रं वर्तते कर्तृकरणयोस्तृतीया। कर्तरि अर्थे करणे अर्थे च तृतीया विभक्ति भवति। तृतीया विभक्ति का अर्थ कर्ता होता है और करण होता है। तो कर्तृ अर्थे करण अर्थे च तृतीया विभक्ति भवति। तत्र कर्ता इत्यनेन किं तात्पर्यं, कस्य कर्तृसंज्ञा भवति इति कर्तृसंज्ञा विधायकं सूत्रं पूर्वम् उपात्तम्। अनन्तरं करणसंज्ञा विधायकस्य सूत्रस्य व्याख्यानं करोति, व्याख्यानम् इच्छति। अतः तदीक्षया सूत्रम् उच्चरति साधकतमं करणम् इति। तस्मिन् येन सूत्रेण तृतीया विभक्तेः अर्थस्य निर्धारणं भवति। तस्मिन्नपि सूत्रे पूर्वं कर्तृपदम् अनन्तरं च करणपदं, कर्तृकरणयोस्तृतीया। अतः पाठक्रमानुरोधात् पूर्वं कर्तृपदार्थस्य निरूपणं कृतम्, इदानीं करणपदार्थस्य निरूपणम् आरभते। यद् करणसंज्ञा कस्य भवति, करणसंज्ञा विधाने किम् अपेक्षते इति व्याख्यातुम् उत्सहते साधकतमं करणम्। अस्मिन्नपि सूत्रे